ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ प्रथमोऽध्यायः चतुर्थः पादः। अथ प्रथमोऽध्यायः चतुर्थः पादः। कारके ध्रुवम् अपाये अपादानम् धीत्रार्थानां भयहेतुः पराजेरसोढः वारणार्थानाम् ईप्सितः अन्तर्दौयेनादर्शनमिच्छति आख्यातोपयोगे जनिकर्तुः प्रकृतिः भुवः प्रभवः कर्मणा यमभिप्रैति ससम्प्रदानम् रुच्यर्थानां प्रीयमाणः श्लाघन्नुस्ताशपां ईप्स्यमानः धारेरुत्तमर्णः स्पृहेरीप्सितः क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः क्रुधद्रुहोरुपसृष्टयो कर्म राधीक्ष्योर्यस्य विप्रश्नः प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता अनुप्रतिगृणश्च साधकतमं करणम्
दिवःकर्म च दिवत्कर्म च परिक्रयणे सम्प्रदानं मन्यतरस्य परिक्रयणे संप्रदानं मन्यतरस्य आधारोऽधिकरणम् आधारोऽधिकरणम् अदिशीन् अज्ञाता आसां कर्म अधिशीन्ता आसां कर्म अभिनिविशश्च विनिविशश्च उपान्वद्भ्यां वसः उपान्वद्यां वसः कर्तुरीप्सिततमं कर्म कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् तथा युक्तं च निप्सितम् अकथितं च अकथितं च अकर्मकधातुभिर्योगे देशकालो भावो गन्तव्योऽध्वा च कर्मगिति वाच्यम् अकर्मकधातुभिर्योगे देशकालो भावो गन्तव्योऽध्वा च कर्म इति वाच्यम् गतबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् अणिकर्ता सनौ गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अणिकर्ता स नौ ऋक्रोरण्यतरस्य अभिवादिदृशोरात्मने अभिवादिदृशोरात्मने पदे वेत्ति वाच्यम् अभिवादिदृशोरात्मने पदे वेत्ति वाच्यम् स्वतन्त्रः कर्ता स्वतन्त्रः कर्ता तत्प्रयोजकश्च तत्प्रयोजकहेतुश्च कर्तृकारकं किम् स्वतन्त्रः कर्ता इति सूत्रेण कर्ता स्वतन्त्रः भवति किन्तु कर्तृकारकं क्रियायाः क्रियाव्यापारस्य यः आश्रयः वर्तते तस्य कर्तृसंज्ञकं भवति सः कर्ता कर्म कर्मकारकं किम् कर्तुरीप्सितमं कर्म इति तदेव प्रधानसूत्रम् अस्माभिः दृष्टं पूर्वकक्षायां कर्ता क्रियया यत् आप्तुम् इच्छति तस्य कर्मसंज्ञकं भवति किल क्रियया यत् आप्तुम् इच्छति तस्य कर्म संज्ञा भवति कारणम् इति किम् साधकतमं प्रकृष्ट उपकारकम् साधनं यत् भवति क्रियासिद्धौ साधकतं तमप्रत्ययेन अत्यन्तम् उपकारकं प्रकृष्ट उपकारकं तस्य करणसंज्ञा भवति अनभिहिते करणकारकस्य तृतीया विभक्तिः भवति सम्प्रदानं किम् कर्मणा यमभिप्रैति स सम्प्रदानम् कर्मणा कर्ता यम संबध्नाति यम अभिप्रैति अस्माभिः दृष्टं वेबसाइट मध्ये यम संबध्नाति संबन्धुम् इच्छति कर्मणा सः संप्रदान संज्ञकः भवति यदा दानक्रियायाः कर्मणा कर्ता यम संबध्नाति तस्य संप्रदान संज्ञा भवति संप्रदाने चतुर्थी इति सूत्रेण चतुर्थी संप्रदान संज्ञकस्य चतुर्थी विभक्तिः भवति अपादानं किम् आधारः अधिकरणम् अपादानं इत्युक्ते ध्रुवम् अपाय अपादानम् इत्युक्ते सेपरेशन
द्वयोः विभागे सति एतावता एव दत्तं वेब्सैट् मध्ये अपि द्वयोः विभागे सति तयोः मध्ये यत् अवधिभूतं भवति पृथक्करणम् इति तत्र उक्तमस्ति। पृथक्करणं ध्रुवम् अपाय अपादानं 1-4-24 पृथक्करणं यस्मात् पदार्थात् अन्य पदार्थस्य पृथक्करणं भवति। यस्मात् पृथक्करणं तस्य उपादानसंज्ञं द्वयोः विभागे सति तदेव उक्तं द्वयोः विभागः पृथक्करणं तयोः मध्ये यस्मात् पदार्थात् पृथक्करणं भवति तस्य अपादानसंज्ञा भवति। तदेव एकस्मात् पदार्थात् अपरस्य पदार्थस्य पृथक्करणम् अस्यां क्रियायाम् एकस्मात् पदार्थात् अन्य पदार्थस्य पृथक्करणं यस्मात् पदार्थात् पृथक्करणं भवति क्रियायां तस्य अपादानसंज्ञा क्रिया अत्र उक्तमस्ति सिद्धान्तकौमुद्या। अपायः इत्युक्ते विश्लेषः तस्मिन् साध्ये अवधिभूतं यत् भवति ध्रुवम् अवधिभूतम् इत्युक्ते यत् द्वयोः मध्ये यत् अवधिभूतं भवति द्वयोः पदार्थयोः मध्ये यत् अवधिभूतं भवति तस्य अपादानसंज्ञं भवति संज्ञकं भवति अपादानसंज्ञा भवति। अधिकरणम् आधारः तु कर्तुः वा कर्मणः वा भवति। आधारः यः आधारः क्रियायाः तत्तु कर्तुः वा कर्मणः वा कस्यापि तस्य अधिकरणसंज्ञा भवति। यथा अस्माभिः दृष्टं देवदत्तः कटे आस्ते माता स्थाल्यां ओदनं पचति तत्तु कर्माधारः भवतु इति कारकानि षट् कारकानि अद्य पूर्वकक्षायां कति सूत्रं दृष्टवन्तः किं सूत्रपर्यन्तम् उपानद्याङ्वसः कर्तुः ईप्सिततमं कर्म तदेव प्रधानसूत्रम्। यद्यपि प्रधानसूत्रं पूर्वम् आधारः यदा अधिकरणं भवति तस्य अपवादसूत्रेण अकर्मकधातूनाम् अधिपूर्वक शींस्तासां धातूनां प्रयोगे अपि यः आधारः भवति तस्य कर्मसंज्ञा इति प्रथमसूत्रम्। द्वितीयसूत्रम् अभिनी पूर्वक विश् धातोः प्रयोगे अपि यः आधारः भवति तस्य कर्मसंज्ञा भवति। उपानद्यां वसाम् इति अत्रापि उप अनु अदि आङ् पूर्वक वस् धातोः येषु उपसर्गेषु कोऽपि उपसर्गः भवतु वस् धातोः पूर्वम् उपसर्गरूपेण तर्हि वस् तर्हि यः आधारः भवति क्रियायाः तस्य कर्मसंज्ञा भवति इति दृष्टम्। अद्य कर्तुः ईप्सितं कर्म कर्तुः ईप्सिततमं कर्म तदपि दृष्टं। कर्ता किं फलम् ईप्सिततमं 1449 कर्तुः ईप्सिततमं कर्म ईप्सिततम इति युक्ते यथा भक्तः हरिं भजते इति वाक्ये भजति और भजते भजनक्रियायाः फलं तुष्टिरूप व्यापारस्य भजनक्रियायाः व्यापारस्य फलं तुष्टिरूपफलं कुत्र द्रष्टुमिच्छति
हरौ अतः हरेः कर्मसंज्ञा कर्मसंज्ञा भवति तदृष्टम् कर्मसु कर्तुः क्रियया आप्तुं क्रियया यत् आप्तुं तत् इष्टतमं भवति तत् कारकं कर्मसंज्ञं भवति क्रियया यत् आप्तुं प्राप्तुं तदपि इष्टतमं यत् आप्तुम् इच्छति तस्य कर्मसंज्ञा यथा हरिं भजति देवदत्तः ओदनं पचति उदाहरणम् अत्र दत्तम् इति अत्र पचनक्रियायाः विक्लिति अनुकूलव्यापारः व्यापारेण देवदत्तः पचनक्रियया ओदनस्य विक्लित्तिम् इच्छति ओदनस्य अतः क्रियायाः फलं कुत्र पश्यति कुत्र द्रष्टुम् इच्छति कर्ता क्रियायाः फलम् अपि सः ओदने एव पश्यति विक्लित्तिरूपम् ओदनस्य विक्लित्तिम् इच्छति इष्ट्वा पचनक्रियां करोति क्रियायाः फलं कुत्र वर्तते ओदने एव वर्तते अतः तदेव इष्टतमं भवति इष्टतमत्वात् कर्मसंज्ञा भवति पचनक्रियायाः सन्दर्भेण देवदत्तस्य इष्टतमं क्रियया यत् आप्तुं किम् आप्तुम् ओदनस्य विक्लित्तिम् आप्तुं प्राप्तुं यत् इष्टतमं भवति तस्य पदार्थस्य कर्मसंज्ञा भवति प्रकृतसूत्रेण इति स्वीक्रियते तथा च तस्य प्रकृतसूत्रेण कर्मसंज्ञा भवति अनन्तरम् अनभिहिते कर्मणि द्वितीया इति सूत्रेण कर्मसंज्ञकपदार्थस्य निर्देशार्थम् इत्युक्ते टु स्पेसिफै टु मेन्शन् निर्देष्टुं तदर्थं द्वितीया विभक्तिः प्रयुज्यते देवदत्तः ओदनं पचति तद्वत् देवदत्तः ग्रामं गच्छति गमनक्रियाया किम् आप्तुं किम् इष्टतमम् आप्तुम् इच्छति ग्राम उत्तरदेश अनुकूल संयोग अनुकूल व्यापारस्य फलं ग्रामे पश्यति देवदत्तः किल गमनक्रियायाः फलं देवदत्तस्य इष्टतमरूपेण ग्रामपदार्थः प्रयुज्यते अतः प्रकृतसूत्रेण ग्रामपदार्थस्य कर्मसंज्ञा तद्वत् देवदत्तः हरिं भजति क्रियाव्यापारस्य तुष्टि अनुकूल परिचारणात्मक इत्युक्ते सर्विंग सेवा तुष्टि अनुकूल व्यापारस्य फलं देवदत्तः कुत्र पश्यति कुत्र द्रष्टुम् इच्छति हरौ अतः हरिपदार्थः देवदत्तस्य इष्टतमरूपेण प्रयुज्यते अतः तस्य कर्मसंज्ञा तद्वत् अपूपपदार्थः इष्टतमरूपेण प्रयुज्यते क्रियाव्यापारस्य फलं कुत्र पश्यति देवदत्तः अपूपेषु अतः अपूपपदार्थस्य अपूपपदार्थः इष्टतमरूपेण वर्तते स्वीक्रियते प्रयुज्यते देवदत्तस्य अतः तस्य कर्मसंज्ञा भवति देवदत्तस्य इति तदपि षष्ठी विशेषे इति सूत्रेण षष्ठी विभक्तिः अपूपपदार्थः प्रयुज्यते इष्टतमरूपेण इति इत्थम्भूते तृतीया तदपि इष्टतमरूपेण अपूपपदार्थः प्रयुज्यते देवदत्तस्य अतः देवदत्तः कर्ता अपूपपदार्थः कर्मसंज्ञा भवति देवदत्तः फलं व्यापारस्य फलम् अपूपे पश्यति अतः अपूपपदार्थस्य इष्टतमरूपेण वर्तमानत्वात् देवदत्तस्य तस्य कर्मसंज्ञा भवति ईप्सिततमम् ईप्सित इति कीदृशं पदम् ईप्सितम् ईप्सा desire no what is desire no or son
सनंत रूपम सनंत पदम सनंत सनंतम ईप्सा आप्तमिचा ईप्सा ईप्सित त प्रत्यय ईप्स that which is most that which is desired not the most desired tama pratyayena that which is most desired tama pratyayena tama iti tarap tamapo gah tama iti तदित प्रत्ययः तेन नूतन प्रातिपदिकं सिद्ध्यति ईप्सिततम यत् आप्तुं यत् इष्टतमं तत् कर्तुः तस्य कर्मसंज्ञा ईप्सिततमं पाणिनिमहर्षिणा प्रकृतसूत्रे ईप्सिततमम् इति शब्दः प्रयुक्तः अस्ति ईप्सिततमम् इत्युक्ते आप्तुं प्राप्तुम् इष्टतमं most desired to accomplish to gain कथम ईप्सिततमं शब्दः सिद्ध्यति इति चेत् तस्य स्वादिगणस्य आप् धातु व्याप्तौ आप्लु व्याप्तौ इत्यर्थे आप्लु धातुः अस्ति आप्तुम् इच्छति अस्मिन् अर्थे सन् प्रत्यये कृते सति सति सप्तमी सन् प्रत्यये कृते कृते सन् प्रत्यये योजिते इत्यर्थः ईप्स इति अतिदेशिक धातुः आतिदेशिक धातु इत्युक्ते किम् derived आतिदेशिक इत्युक्ते डिरैव्ड अतः धातुपाठे वर्तते वा ईप्स न धातुपाठे न दृश्यते आतिदेशिकत्वात् आप् धातोः ईप्स इति नूतन धातुः सिद्ध्यति अतः आतिदेशिक धातुः न तु औपदेशिक धातुः अनौपदेशिक धातुत्वात् धातुपाठे न दृश्यते ईप्स इति आतिदेशिक धातुः अस्मात् कर्मणि कर्मणिक्ता त इति प्रत्ययः कर्मणि अर्थे प्रयुज्यते किल केन सूत्रेण त प्रत्ययः लह कर्मणि च भावे च कर्मकेभ्यः अनन्तरं किम् अस्ति त कृत्य कलर्ताः कर्म इति सूत्रमस्ति तिङन्त अथवा कृदन्त विषये पश्यामः एतत् सूत्रं तृतीय अध्याये चतुर्थ पादे वर्तते कर्तरी कृत अनन्तरं लह कर्मणि च भावे च अकर्मकेभ्यः तयोः पश्यतु तयोः कृत्य त कलर्ताः तयोः कृत्य त कलर्तः इति सूत्रेण त प्रत्ययः वर्तते तयोः इत्युक्ते भावकर्मणोः कृत्य प्रत्ययाः त प्रत्ययः खलर्ताः कलर्त प्रत्ययः अपि प्रत्ययः प्रयुज्यन्ते धातोः अतः त प्रत्ययः तयोः इत्युक्ते भावकर्मणोः अतः अत्र त कर्मणि त प्रत्यये कृते सति ईप्सित इति शब्दः सिद्ध्यति आप्तुम् इष्टम् ईप्सितम् that which is desired to gain एतादृशेषु सर्वेषु अपि ईप्सितेषु यत् प्रकर्षेण ईप्सितम् ईप्सितेषु इति कीदृशी सप्तमी ईप्सितेषु सर्वेषु एतादृशेषु सर्वेषु ईप्सितेषु यत् प्रकर्षेण ईप्सितम् सप्तमी निर्धारण सप्तमी तत् ईप्सितेषु पदार्थेषु यत् ईप्सितम् सप्तमी एव कीदृशी सप्तमी रसोऽहम् अप्सु कौन्तेय तद्वत् ईप्सितेषु यत् ईप्सितम् तस्य निर्देशार्थम् अतिशायने तमप् इष्टनौ इष्टन्नपि
इष्टन् प्रत्यय कनिष्ठ ज्येष्ठ इष्टनपि प्रत्ययः प्रयुज्यते। अत्र तम प्रत्ययः प्रयुज्यते। तम प्रत्ययं कृत्वा ईप्सिततम इति शब्दः सिद्ध्यति। ईप्सिततमस्य प्रकृतसूत्रेण ईप्सितेषु पदार्थेषु यत् ईप्सितं तस्य कर्मसंज्ञा भवति। अत्र इदं स्मर्तव्यम्, ईप्सिततमम् इत्यनेन कर्तुः स्वस्य रुचिः कीदृशी वर्तते इति चिन्तनं न क्रियते। कृपया मर्यताम्। मोस्ट डिसैर्ड इत्युक्ते न स्वस्य रुचिः कीदृशी वर्तते इति चिन्तनं न क्रियते। कर्तुः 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 अत्र षष्ठी विभक्तिः कर्तृकर्मणो कृति इति सूत्रेण षष्ठी। कर्तुः स्वस्य रुचिः कीदृशी वर्तते इति न चिन्तनं। not that object is that he likes, that is not the meaning. केवलं क्रियया कर्ता किम इच्छति तदेव, not the object of liking. Otherwise रुच्यर्थानां प्रियमाणः, that by that become षष्ठी चतुर्थी। क्रियया यत् आप्तुम् इच्छति तदेव तस्यैव कर्मसंज्ञा इति अस्य एव अत्र चिन्तनं करणीयं। दिस् इस् इम्पोर्टेण्ट् पॉइंट। क्रियया यत् आप्तुम् इच्छति, न तु कर्तुः फॉर कर्ता रुचि द टेस्ट कीदृशी वर्तते इति न अत्र अस्ति। तदर्थः अत्र नास्ति। तदर्थे रुच्यर्थानां प्रियमाणः सूत्रेण कर्तुः संप्रदानसंज्ञा संप्रदानसंज्ञत्वा षष्ठी चतुर्थी विभक्तिः भवति। यथा मह्यं मोदकं रोचते तद्। यथा कस्यचन देवदत्तस्य यद्यपि अपूपाः द्वेष्याः स्युः। द्वेष्याः स्युः इति किं? द्वेष्यः देवदत्तस्य द्वेष्य रूपेण अपूपाः वर्तन्ते, तथापि देवदत्तः अपूपानां पचनक्रियां करोति। देवदत्ता डजन्ट लाइक अपूपा। यद्यपि न देवदत्तः न इच्छति, तस्य रुचिः नास्ति अपूपं प्रति, तथापि देवदत्तः अपूपानां पचनक्रियां करोति। अतः देवदत्तः अपूपान् पचति इत्युक्ते किं? कः अर्थः? देवदत्तः अपूपम् इच्छति वा? न। देवदत्तस्य रुचिः अपूपे नास्ति। तदर्थः नास्ति अत्र। अपूपान् पचति केवलं पचनक्रियायाः, अपूपः एव पचनक्रियायाः सन्दर्भेन आप्तुम् इष्टतमम् ईप्सिततमाः सन्ति। यतः पचनक्रियायाः फलं कुत्र पश्यति देवदत्तः? अपूपेषु पश्यति, अतः न अन्यत्र। अतः एव तस्य कर्मसंज्ञा। न तु देवदत्तस्य रुचिः अपूपे वर्तते इति अर्थः नास्ति। क्रियायाः फलं, पचनक्रियायाः फलं कुत्र पश्यति? अपूपेषु पश्यति, अतः तस्य कर्मसंज्ञा। अतः क्रियया यत् आप्तुम् इच्छति, यत् इष्टतमं प्राप्तुम् आप्तुम् इच्छति, तस्य एव कर्मसंज्ञा। न तु कर्तुः कर्ता किम् इच्छति इत्यर्थः नास्ति। एवं देवदत्तः विषं भुङ्क्ते। देवदत्तः विषं भुङ्क्ते, विषं खादति, विषं भुङ्क्ते। इच्छति वा विषं कोऽपि? न। किन्तु विषं भुङ्क्ते। स्वेच्छया अनिच्छया वा? अत्रापि स्वेच्छया इच्छति, अनिच्छया वा इच्छति। परन्तु इदं विषम् अहं भोक्ष्ये इति ज्ञात्वा चिन्तयित्वा विषं भुञ्जानः देवदत्तः भोजनक्रियायाः फलं कुत्र पश्यति? विषये पश्यति। गलविलसंयोगरूपफलं विषये पश्यति, अतः तस्य ईप्सितमत्वम् अस्ति। ईप्सितमत्वात् कर्मसंज्ञा। भोजनक्रियाया भुङ्क्ते इति भोजनक्रिया, भोजनक्रियायाः फलं विषपदार्थे देवदत्तः पश्यति, अतः तस्य क्रियाया यत् आप्तुम् इच्छति
बिल संयोग रूप फलम गल बिल संयोग रूप फलम विषे देवदत्तः पश्यति भोजन क्रियायाः फलम अतः विष पदार्थस्य कर्म संज्ञा न तो विषं प्रति तस्य अभिरुचिः अस्ति इति अर्थः नास्ति क्रियया यत् आप्तुम् इच्छति तदेव तद्वत् अकर्मक धातवः कासाञ्चन क्रियाणां सन्दर्भेन अकर्मक धातूनां विषये अकर्मक धातुः इत्युक्ते किं कर्म न विद्यते यस्य धातोः सः अकर्मक धातुः इत्युक्ते व्यापारस्य फलं तथा फलस्य आश्रयमपि कर्ता फलस्य आश्रयमपि कर्ता एव भवति तदेव अकर्मक धातुः किल फलव्यापारयोः समानाधिकरणं समानाधिकरणवाचकत्वम् अकर्मकत्वम् अतः स्वयं कर्ता एव अस्ति कासाञ्चन क्रियाणाम् अकर्मक क्रियाणां सन्दर्भेन कर्तुः ईप्सिततमं स्वयं कर्ता एव अस्ति कश्चन अन्य पदार्थः नास्ति अकर्मक धातूनां विषये क्रियाणां फलम् ईप्सिततमम् आप्तुं फलं कर्ता कुत्र पश्यति स्वस्मिन् एव पश्यति अन्य पदार्थे न यथा आसन शयन वर्धनादि क्रियाणां फलं कुत्र कर्ता पश्यति देवदत्तः पश्यति स्वस्मिन् एव अतः एतासां क्रियाणां विषये कर्तुः ईप्सिततमं कः भवति कर्ता एव न तु कर्म अकर्मक धातुत्वात् अस्यां स्थितौ एतेषामर्थानां हस् शीङ् वृद्ध इत्यादयः अनेके धातवः सन्ति अस् धातुः शीङ् धातुः वृद्ध धातुः स्था धातुः उपपूर्वक विश् धातुः अपि इति अनेके धातवः सन्ति इत्यादयः ये धातवः तेषां कर्मपदं न सम्भवति एतादृशाः धातवः धातुपाठे अकर्मक धातवः इति नाम्ना परिगणिताः सन्ति अकर्मक अकर्मकः इति बहुव्रीहि समासः कर्म न विद्यते यस्य धातोः सः धातुः अकर्मक धातुः धातुपाठे आगत्य कति अकर्मकाः सन्ति कति अकर्मकाः 50 धातवः अकर्मक धातवः सन्ति एतेषाम् आवली अत्र द्रष्टुं शक्यते कुत्र धातुपाठे ईप्सितत्वस्य आधारेण पदार्थानां विभाजनम् क्रियायाः सन्दर्भे कर्तृदृष्ट्या ईप्सितत्वस्य आधारेण पदार्थानां त्रिषु गणेषु विभाजनं संभवति प्रथम विभाजनं ते पदार्थाः ईप्सिताः ते पदार्थाः द्वेष्याः ते पदार्थाः ये उपेक्ष्याः उपेक्ष्याः इत्युक्ते किम् तस्मिन् तस्य तत्प्रति रागः अपि नास्ति द्वेषः अपि नास्ति ते पदार्थाः ये ईप्सिताः सन्ति एतादृशेषु पदार्थेषु यः प्रकर्षेण ईप्सितः सः ईप्सिततमः इति नाम्ना निर्दिश्यते तथा च तस्य प्रकृतसूत्रेण कर्मसंज्ञा अन्येषां पदार्थानाम् इत्युक्ते ये ईप्सिताः सन्ति परन्तु ईप्सिततमाः न सन्ति तस्य कर्मसंज्ञा न भवति ये ईप्सिताः किन्तु न तु ईप्सिततमाः तेषां कर्मसंज्ञा न भवति एतत् स्पष्टीकर्तुम् एव सूत्रे ईप्सिततम इति तमप्रत्ययान्तशब्दस्य ग्रहणं कृतं वर्तते ते पदार्थाः द्वेष्याः सन्ति तथा युक्तम् अनीशितम् इति अग्रिमसूत्रमस्ति तत्तेन ये पदार्थाः द्वेष्यः तस्यापि
कर्मसंज्ञा भवति। ते पदार्थाः उपेक्ष्याः इत्युक्ते ईप्सिताः अपि न द्वेष्याः अपि न, तेषां विषये कर्तुः मनसि औदासीन्यं वर्तते। तेषामपि तथा युक्तम् अनीषितम् इति सूत्रेण कर्मसंज्ञा एव। अतः यत् पदार्थाः द्वेष्याः, ये पदार्थाः उपेक्ष्याः, तेषां कर्तुः न तु ईप्सिततम, यद्यपि न ईप्सिताः न सन्ति तथापि कर्मसंज्ञा, किन्तु ईप्सितेषु पदार्थेषु यत् ईप्सिततमं वर्तते तस्य कर्मसंज्ञा भवति इति पदार्थानां विभाजनं क्रियते। ईप्सितत्वस्य आधारेण पदार्थानां विभाजनम्। यथा उदाहरणं तत्र न दत्तमस्ति। देवदत्तः भोजनालये हस्तेन अन्नं खादति किल। देवदत्तः भोजनालये हस्तेन अन्नं भुङ्क्ते, अन्नं खादति। अत्र कति पदार्थाः सन्ति? कर्ता अस्ति देवदत्तः, भोजनालयः आधारः, आधारः भोजनालयः, हस्त हस्त इति कर्ण, हस्तेन भोजन तस्य तदेव ईप्सिततमम्। यद्यपि भोजनालयः अस्ति, भोजनालय इति एकः पदार्थः, हस्त इति अन्य पदार्थः अस्ति, तथापि ते न तु ईप्सिताः, न ईप्सिततमाः। यद्यपि ईप्सिताः, तेषां विना कर्म न क्रिया न सिद्ध्यति। यद्यपि ईप्सितः तथापि तेषु पदार्थेषु यत् ईप्सितमं क्रियया यत् आप्तुम् इच्छति, गल विल संयोग रूप फलं कुत्र पश्यति? भोजने, अन्नम्, अन्ने पश्यति। अतः अन्न पदार्थस्य कर्मसंज्ञा भवति। अतः अन्नं भोजनालये तत्तु क्रियायाः आधारः, अतः अधिकरणसंज्ञा भवति, आधारस्य अधिकरणम्। हस्त इति साधक प्रकृष्ट उपकारक प्रकृष्ट उपकारकं भवति, अतः तस्य करणसंज्ञा। ईप्सिततमत्वात् गल विल संयोग रूप फलं देवदत्तः अन्ने पश्यति, तदेव ईप्सिततमं भवति। क्रिया आप्तुम् इच्छति ईप्सिततमं, तस्य कर्मसंज्ञा। अन्येषां पदार्थानां ये ईप्सिताः परन्तु ईप्सिततमाः न सन्ति, तेषां कर्मसंज्ञा न भवति। एतत् स्पष्टीकर्तुम् एव ईप्सिततमम् इति तमप्रत्ययान्त शब्दस्य ग्रहणं कृतमस्ति। अत्र कर्तुः किम् इति किमर्थम् तत् पश्यामः। ईप्सितम् इति किमर्थम्? ये पदार्थाः ईप्सिताः सन्ति, अनेके पदार्थाः सन्ति, ते सर्वे ईप्सिताः, परन्तु ईप्सिततमाः न सन्ति, तेषां विषये प्रकृतसूत्रेण कर्मसंज्ञा न भवति। यथा देवदत्तः पयसा ओदनं भुङ्क्ते। पयसा इत्युक्ते किम्? पयसा ओदनं भुङ्क्ते। यद्यपि देवदत्तः ओदनम् अपि भुङ्क्ते, पयः अपि भुङ्क्ते। पयः इत्युक्ते किम्? पयः शब्दः, पयस् इति मिल्क्। पयसा ओदनं भुङ्क्ते, पयसा सह इति सह तृतीया। पयसा सह ओदनं भुङ्क्ते। पयः अपि भुङ्क्ते वा न भुङ्क्ते? पयः अपि भुङ्क्ते एव देवदत्तः किल। ओदनमपि भुङ्क्ते, पयसा सह ओदनं भुङ्क्ते along with milk,
इट टेक्स राइस। ओदनमपि भुङ्क्ते पयः अपि भुङ्क्ते, तथापि भोजनक्रियायाः सन्दर्भे किम् ईप्सितमं भवति? देवदत्तस्य ईप्सिततमपदार्थः ओदनम् एव। पयः तु ओदनस्य संस्काराय, संस्कारः इत्युक्ते किम्? विशेष्यं What संस्कार? संस्कार इज मिक्सचर, ओदनस्य संस्कारस्य। ओदनः नास्ति चेत् पयसः अपि न उपयोगः इति आशयः। ओदनस्य संस्काराय, right? It mixes milk, rice with milk, or milk with rice. But with pradhana karma to odanam. ओदनस्य संस्काराय प्रयुज्यते। ओदनः नास्ति चेत् पयसः अपि न उपयोगः। अथवा instead of पयसा तत्र उपलेख्यम्, उपलेख्येन सह, उपलेख्यम् इत्युक्ते किम्? दध्यन्नं खादति। उपलेख्यम् इत्युक्ते किम्? पिकल, पिकल उपलेख्य। उपलेख्येन सह दध्यन्नं खादति। केवलम् उपलेख्यं कोऽपि खादति वा? न। ओदनस्य संस्काररूपेण एव उपलेख्यं भवति। अतः ओदनं नास्ति चेत् कथं, किं प्रयोजनं वर्तते उपलेख्यस्य? अतः अतः ईप्सिततमम् ओदनं भवति। अतः तस्य कर्मसंज्ञा पयशब्दस्य अप्रधानत्वात्। न तु तस्य सः तृतीया। पयसा सः इति न अत्र नास्ति, यद्यपि नास्ति तत्र सः अस्ति इति अवगन्तव्यं। पयसा सः तृतीया, न तु पयः ओदनं च भुङ्क्ते। पयसा सह ओदनं भुङ्क्ते, उपलेख्येन सह दध्यन्नं भुङ्क्ते देवदत्तः। यद्यपि अनेके पदार्थाः द्वौ पदार्थौ यद्यपि स्तः, तथापि ओदनम् ईप्सिततमत्वात् तस्य कर्मसंज्ञा। अतः पयः यद्यपि ईप्सितं वा न ईप्सितम्, अनीप्सितम्, ईप्सितमेव, ईप्सितं भवितुम् अर्हति, तथापि ओदनसदृशम् ईप्सिततमं नास्ति। पयसः ईप्सिततमत्वं नास्ति ओदनसदृशम्। अतः केवलम् ओदनस्य एव प्रकृतसूत्रेण कर्मसंज्ञा भवति। पयः पदार्थः तु साधकतमं करणम् इति एव करणसंज्ञा विधीयते। अत्र उक्तमस्ति साधकतमं करणम्, अथवा सः तृतीया अपि तत्तु कर्तुः विवक्षा एव। साधकतमं करणम् इति करणसंज्ञा वा अथवा सः तृतीया इति तदपि कर्तुः विवक्षा एव। मया उक्तं सः तृतीया इति। अत्र पयपदार्थः साधकतमं करणम् इति सूत्रेण करणसंज्ञा विधीयते इति उक्तमस्ति। अवगच्छति वा? पयः तदर्थमेव मया उपलेख्यम् इति उक्तमस्ति। उपलेख्यं पिकल। कोऽपि उपलेख्यम् एव न खादति, उपलेख्येन सह दध्यन्नं खादति। अत्र पयपदार्थः सः तृतीया उपपदविभक्तिः अथवा साधकतमं करणम् इति सूत्रेण करणसंज्ञा अपि भवति। तत्तु कर्तुः विवक्षा एव, वक्तुः विवक्षा एव। साधकतमं करणम् इति करणसंज्ञा, न तु हेतौ। अतः हेतु न भवति। किमर्थं हेतुः न भवति? अस्माभिः दृष्टं करणहेतोः कः भेदः? कः भेदः? पूर्वं दृष्टं द्रव्यगुणव्यापारजनकत्वे सति निर्व्यापार सव्यापारवृत्ति यत् तत् हेतुत्वं। किन्तु करणसंज्ञस्य विषये, करणकारकस्य विषये तत्र क्रियाजनकत्वम् अस्ति, सव्यापारत्वम् अपि।
किल क्रियाजनकत्वं सति व्यापारवृत्तिवत् यत् तत् करणत्वम् यथा अस्माभिः दृष्टं पश्यतु कुत्र अस्ति एकनिमिषम् तत्र पश्यतु द्रव्यगुण क्रियाजनकत्वे सति निर्व्यापार सव्यापारवृत्ति यत् तत् हेतुत्वम् क्रियामात्रजनकत्वे सति व्यापारवृत्तिवत् यत् तत् करणत्वम् यथा बाणेन हन्ति बाण इति तत्र करणसंज्ञा बाणस्य करणसंज्ञा कथम् अननक्रियायाः जनकः बाणः व्यापारवान् बाणः अतः बाणः करणम् क्रियासिद्धौ यत् प्रकृष्ट उपकारकम् तत् करणसंज्ञकं भवति क्रिया सिद्धौ यत् प्रकृष्ट उपकारकम् तस्य करणसंज्ञकं भवति अत्रापि संस्काररूपेण पयपदार्थः वर्तते क्रियासिद्धौ अतः तस्य करणसंज्ञा तदर्थमेव संस्कारः इति उक्तमस्ति कुत्र ओदनस्य संस्कारः इत्युक्ते किम् संस्कारः इत्युक्ते प्यूरिफिकेशन और मिक्सिंग ओदनस्य otherwise we cannot eat odana alone therefore bhojana kriyayaah prakrishta upakarakam पयस् यद्यपि ओदनः तु ईप्सितमत्वात् कर्म कारकम् किन्तु क्रिया सिद्धौ भोजन क्रियायाः सिद्धौ यत् प्रकृष्टोपकारकं तद्दृष्ट्या पयस् शब्दस्य करणसंज्ञा भवति साधकतमं करणम् इति सूत्रेण क्रियासिद्धौ प्रकृष्टोपकारकं तदेव उक्तं मया वक्तुः विवक्षा पयसा सह ओदनं भुङ्क्ते अथवा अतः पयस् इति साधकतमं करणमेव सम्यक् भवति किमर्थं पयसा इति तेन ओदनस्य संस्कारः सम्भवति अतः प्रकृष्ट उपकारकत्वात् तस्य करणसंज्ञा किन्तु देवदत्तः उपलेख्येन सह ओदनं दध्यन्नं भुङ्क्ते तत्र दध्यन्नं तु संस्कृतः अन्नमेव तत्र उपलेख्येन सह तृतीया तत्र किन्तु अत्र पयसा ओदनस्य संस्कारः भवति ओदनस्य कर्मसंज्ञा पयसः तु क्रियायाः प्रकृष्ट उपकारकत्वात् तस्य साधकतमं करणम् हेतुः न भवति एव करणं भवति वा अथवा करणतृतीया अथवा उपपदतृतीया इति पृच्छे तत्र वक्तुः विवक्षाम् अनुसृत्य करणकारकम् अथवा उपपद विभक्तिः करणकारकविभक्तिः वा उपपदविभक्तिः वा भवति तत्तु वक्तुः विवक्षा एव मया उक्तम् उपपदविभक्तिः सकतृतीया किन्तु अत्र साधकतमं करणम् इति उक्तमस्ति तदपि तत्तु सम्यक् एव स्वीकर्तव्यं साधकतमम् अस्ति पदार्थस्य अतः करणसंज्ञकत्वात् तृतीया विभक्तिः पयसा तदेव पूर्वम् उक्तम् ओदनस्य संस्कारस्य रूपेण पयः प्रयुज्यते तद्विना क्रियासिद्धिः न भवति ओदनपदार्थस्य खाद्यत्वं न सिद्ध्यति अतः प्रकृष्ट उपकारकत्वात् तस्य करणसंज्ञा
भवतु क्षम्यतां जी. Only if saha is there, we can tell sahayukte tritiya va? न सः इति वर्तते वा न वर्तते तत्र परिगणितपदात् अथवा पदान्तरात् अथवा अर्थविशेष यद्यपि सः इति पदं न दृश्यते तथापि यथा रामः सीतया वनं गच्छति तत्र सः नास्ति सीता इति सीतया इति तृतीया विभक्ति कीदृशी तृतीया कारणतृतीया न No. क्रिया सिद्धौ सीता न प्रकृष्ट उपकारकम् क्रिया सीता विनामपि रामेण वनं गन्तुं शक्यते किल कीदृशी तृतीया सीता तत्र Sahayukte. सः तृतीया सः इति पदं नास्ति तत्रापि तथापि तृतीया एव कीदृशी तृतीया कर्ण न एतौ न तत्तु उपपद विभक्तिः एव सः तृतीया एव सः इति तत्र यद्यपि नास्ति तथापि अवगन्तव्यं सः इति अस्ति सीतया सह वनं गच्छति Okay. भवतु कर्तुः किम् इति किमर्थम् अन्यकारकस्य यत् ईप्सितमं तस्य प्रकृतसूत्रेण कर्मसंज्ञा न भवति अन्यकारकस्य इत्युक्ते कर्तारं विना अन्यकारकस्य यथा देवदत्तः माशेषु अश्वान् बध्नाति बध्नाति न तु बध्नाति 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 माशेषु माशेषु अश्वान् बध्नाति देवदत्तः अश्वान् बध्नाति कुत्र माशेषु इत्यत्र कर्तुः देवदत्तस्य बन्धनक्रियायाः सन्दर्भेन ईप्सितपदार्थः अश्वः अतः तस्य कर्मसंज्ञा अवश्यं भवति एव ईप्सिततमं क्रियया बन्धनक्रियया ईप्सिततमम् आप्तुं प्राप्तुम् ईप्सिततमं यत् कारकं भवति किं तत् अश्व एव अत्र बन्धनक्रियायाः फलम् अश्वेषु पश्यति देवदत्तः अतः तस्य कर्मसंज्ञा एव किन्तु परन्तु अश्वपदार्थस्य ईप्सिताः ये माशाः ते अपि कर्मसंज्ञा भवति वा न माशेषु कर्मसंज्ञा तेषां न कर्मसंज्ञा भवति माशेषु इति अश्वपदार्थस्य ईप्सिताः इत्युक्ते अश्वाः माशान् इच्छन्ति तस्य कर्मसंज्ञा न भवति तस्य कर्मसंज्ञा न भवति माशेषु इत्युक्ते माशेषु कीदृशी सप्तमी माशेषु कीदृशी सप्तमी विषय सप्तमी निर्धारणं न तु निर्धारणं माशेषु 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 near the grass. समीपे oh. समीपे इत्यर्थः समीपे इति अत्र यद्यपि समीपे इति पदं नास्ति तथापि अवगन्तव्यं समीपे जी समीपे will come द्वितीया समीपे by द्वितीय सप्तमी also सप्तमी is so उपपद सप्तमी वा कारक सप्तमी वा तदेव प्रश्नः दूरान्तिकार्तेभ्यः अस्माभिः दृष्टं किल दूरान्ति दूरे ग्रामस्य अन्तिके ग्रामस्य इत्यादि उदाहरणं दृष्टम् उदाहरणानि दृष्टानि एव अन्तिके इत्युक्ते किं ग्रामस्य अन्तिके ग्रामस्य समीपे माशे तत्र तु ग्रामस्य इति षष्ठी विभक्ति ग्रामस्य अत्र
ग्रामस्य समीपे तत्र तु दूर मासेषु इत्युक्ते मासस्य समीपे इति इति अर्थः तत्र भवति। मासस्य भाषाणां समीपे तदेव अर्थः, माषाणां समीपे, किन्तु मासेषु इति उक्तमस्ति। यद्यपि माषस्य समीपे इति वक्तुं शक्यते, किन्तु अत्र मासेषु इति उक्तम् अस्ति, अतः चिन्तयामि विषयसप्तमी इति। विषयसप्तमी मासेषु विषयसप्तमी। देवदत्ता ties the horse near the grounds इति विषयसप्तमी। यद्यपि अश्वाः माशान् इच्छति तथापि तस्य कर्मसंज्ञा न भवति। कर्ता क्रियया यत् आप्तुम् इच्छति तस्यैव कर्मसंज्ञा, न तु अश्वपदार्थस्य ईप्सिताः ये माशाः तेषां कर्मसंज्ञा न भवति। अतः एव कर्तुः इति उक्तम् अस्ति, न तु कर्मणः, केवलं न तु कर्मणः वा अन्य पदार्थस्य वा, कर्तुः एव यत् ईप्सितमं तस्य एव कर्मसंज्ञा। मासेषु you can take it as विषय सप्तमी, that is better. Okay, here that meaning. इति आधारः, this is आधारः अधिकरणं। कीदृशः आधारः? औपश्लेषिकः अथवा वैषयिकः अथवा अभिव्यापकः? वैषयिक। मासेषु, that is better. So near, among, that near, that is meaning. यत्र साक्षात् समीप्यं न वर्तते परन्तु कथञ्चित् आश्रयस्य बोधः अवश्यति। Yes. Okay. Where it is given? Kutra asti? I don't know, I have taken notes. Please repeat again. Vadatu. यत्र साक्षात् समीप्यं न वर्तते परन्तु कथञ्चित् आश्रयस्य बोधः अवश्यं भवति। कीदृशी सप्तमी? वैषयिकं। सम्यक् एव अतः विषय सप्तमी एव। मया दत्तं वा नोट्स्? In the class only when Okay. you were explaining each and every sutra. Yes. No? Yes. विषय सप्तमी। अथवा देवदत्तः माषस्य समीपे इत्युक्ते तत्र समीपे इति दूरान्तिकार्थेभ्यः तेन उपपदसप्तमी, किन्तु माषाणां समीपे इति न उक्तम् अस्ति अत्र, मासेषु एव, अतः विषयसप्तमी एव। ओके, सामीप्यं, समीपे। आधारः अधिकरणं तत्र वर्तते इति चिन्तयामि। तत्र आधारः, क्षम्यताम् एकनिमिषम्, आधारः अधिकरणं सूत्रसंज्ञा का? 1445 आधारः तत्र वैषयिक सप्तमी। द्वारे नियुक्तः मासे दीयते, मासस्य समीपे। औपश्लेषिका, यत्र साक्षात् सामीप्यम् उत व्याप्ति न वर्तते कथञ्चित् आश्रयस्य बोधः अवश्यं भवति, तत्र वैषयिक अधिकरणम्। यस्, किन्तु अत्र सामीप्यं वर्तते किल, therefore we can take it as औपश्लेषिका, not विषय. Please change it. यत्र एकपदार्थः अन्य पदार्थस्य केवलं कञ्चन अंशं व्याप्नोति तथा च द्वयोः पदार्थयोः पृथक्करणम् अपि सरलम्।
तत्र औपश्लेषिकम् अधिकरणम् इति प्रयुज्यते। देवदत्तः कटे अस्ति, अत्र पश्यतु सामीप्यस्य आधारेण प्राप्तम् अधिकरणमपि औपश्लेषिकम् एव। यथा गङ्गायां घोषः इत्युक्ते गङ्गायाः समीपे, तद्वत् माशेषु इत्युक्ते माषाणां समीपे, माषस्य द्वारे नियुक्तः इत्युक्ते द्वारस्य समीपे, मासे दीयते मासस्य समीपे। औपश्लेषिक न तु वैषयिक। व्याकरणशास्त्रे वर्णानां सामीप्य न तु ओके, दट् नाट् रिक्वैर्ड। सो माशेषु इस् औपश्लेषिक अधिकरण सप्तमी एव भवतु। कर्म इति अनुवृत्तौ पुनः कर्मग्रहणम् आधार निवृत्त्यर्थम्। कर्म इति किमर्थम् अत्र पुनः उक्तमस्ति? यद्यपि कर्म इति अनुवृत्तिरूपेण यद्यपि कस्मिन् सूत्रात् अनुवृत्तिरूपेण आगच्छति, अधीशिंस्तासां कर्म, यद्यपि कर्म इति पदस्य अनुवृत्तिः अस्ति, तथापि सूत्रे कर्म इति उक्तम् अस्ति। किमर्थम्? आधार निवृत्त्यर्थम्। तदर्थमेव पुनः कर्म पदस्य ग्रहणं भवति सूत्रे। कर्म इति अनुवृत्तौ पुनः कर्मग्रहणम् आधार निवृत्त्यर्थम्। अधीशिंस्तासां कर्म इति अस्मात् सूत्रात् कर्म इति पदस्य यद्यपि अनुवृत्तिः अस्ति, अवश्यं सम्भवति, तथापि एतादृशीम् अनुवृत्तिं त्यक्त्वा पाणिनिमहर्षिणा प्रकृतसूत्रे पुनः कर्म इति पदस्य निर्देशः कृतः अस्ति। किमर्थम्? आधारस्य आधार निवृत्त्यर्थम्। अयं निर्देशः आधारः इति पदस्य निवारणार्थम् एव, निवृत्त्यर्थम् एव कृतमस्ति। इत्युक्ते पूर्वेषु सूत्रेषु यत्र यत्र कर्म इति पदम् अनुवर्तते तत्र आधारशब्दस्य अपि अनुवृत्तिः अस्ति। आधारः इति अधिकरणम् सूत्रात् आधारः पदस्यापि अनुवृत्तिः भवति, यत्र कर्म पदस्य अनुवृत्तिः भवति। किन्तु अत्रापि कर्म इति अनुवृत्त्या ग्रहणं क्रियते चेत् किं भवति? आधारशब्दस्यापि अनुवृत्तिः अवश्यं भवति, तेन आधारस्य कर्मसंज्ञा भवति। तत्तु अत्र न इष्यते। अतः परन्तु एतादृशीम् अनुवृत्तिं स्वीकुर्मः चेत् किं भवति? देवदत्तः ग्रामं गच्छति, गेहं प्रविशति इत्यादिषु उदाहरणेषु कर्मसंज्ञा भवेत्। यतः हि एतादृशेषु उदाहरणेषु एव ग्रामपदार्थस्य एकपदार्थस्य वा आधारत्वमपि वर्तते। परन्तु ओदनं पचति सक्तुं पिबति, अत्र इत्यादिषु उदाहरणेषु ओदन सक्तु आदीनाम् आधारत्व अभावात् कर्मसंज्ञा एव न स्यात्। तथा मा भूदिति उक्ते कर्तुः ईप्सिततमः नित्यमेव आधारत्वे तद् अभावे अपि च कर्मसंज्ञा अवश्यं भवति एवं स्यात् इति स्पष्टीकर्तुम् एव आधारभिन्नस्थले अपि कर्मसंज्ञा विधानार्थं पाणिनिमहर्षिणा प्रकृतसूत्रे कर्मपदस्य पृथक् ग्रहणं कृतम् अस्ति। We follow? Simple only it is. Understand? No. Yes or no? Half knowledge is dangerous. Is meaning clear or not? No. Yes or no? Once again, can you please say? I will Yes. explain in English. See, adishing astasam karma. From that sutra, karma coming as anuvritti or not? To the sutra, kartuhu ipsitamam karma. Anuvritti asti va nasti va? Karma padasya. So here adharaha also anuvritti is there up to 48. Okay. Then in all this sutra, yat adharaha tasya karma sanya. So karma, if it is brought as anuvritti, adharaha is also understood. Because karma sanya is ordained to what? Adharaha. So karma, adharaha goes along with karma. Yaha adharaha tasya, by the sutra 46, 47, 48, tasya ka sanya? Karma sanya.
Karma Sangha. So if karma is not mentioned here in the sutra, suppose, if you bring this as karma as anuvritti, along with karma, adara will be understood or not? Yes. As it is understood in this sutra, as it is understood in this sutra, as here also yaha adaraha tasya karma sangya, similarly here also kartuhu ichitam yaha adaraha, something like that will come. Kartuhu ichitatam yaha adaraha, tasya karma sangya bhavati. Then that becomes a problem. Suppose if you say, Devadattaha, that is the example. Devadattaha odanam pachati. Then what will happen? Devadattaha odanam pachati. Odana is what? Odana is Karma. adara, right? Okay. But is it adara? No. No. Odanam pachati. That is example, stock example. Devadattaha odanam pachati. Odana shabdasya adara adaratvam asti va. No. Last. Adaratvam means that locus in where the kriya happens, that is called adara. The sutra, if you take adi, shing, stang, etc., adi purvaka shing dhatu, the locus where the kriya, what kriya? Shayana kriya happens. That is the adara. That adara will take what sanya? Karma sanya. That's why we say adishete, kutra, wherever it is, the place, locus, right? That will take, that is adara, that will take karma sanya. Yes or no? Examples. What is the example we saw? Adi, shing, stasam. Devadattaha, adi purvaka shing the Harihi Vaikuntam Adishayate. Vaikuntam adishyate. Why Vaikuntam? Why not Vaikunte? Vaikunte adara must be adhikaranam. Adhikarana will be saptami, right? But here adara will not take saptami. Adara, it is not adara sanya, first of all. It is karma sanya is ordained by the sutra adishing stasam karma. Therefore Vaikuntam adishyate, not Vaikunte, right? Similarly, suppose if karma is not there in the 49th sutra, kartuhi tamam yaha adaraha, kartuhi ipsitatamaha yaha adara, tasya karma sanya, then what will happen? Then Devadattaha odanam pachati, that odanam becomes what? Adara. Adara for what? It becomes, is it adara in the sentence? He No, cooks. it is not. How can be adara? Adara means the locus where the action happens. Pachanakriya happens. Okay. Happens to the locus odanam. No. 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 Odanam is, in fact, it is what is cooked. It is not the adara for odanam. Adara could be either for the karta or for the karma. That is what we saw. Kartuhu or atva karta karma dwara kriyaha ashyaha yatra bhavati tasyeva adaraha adhikaranam iti we saw, right? Devadattaha grihe odanam pashyati. Griha is Devadatta kartuhu adaraha. Or Devadattaha stalyam odanam pashyati. Stali is the adara, right? Now Devadattaha odanam pashyati, when you say, how can odanam be the adara for pachanakriya? It is a locus of the pachanakriya. No, it cannot be, right? Adaratvam, odanasya adaratvam nasti. Whereas, the other example, what was given? Devadattaha gramam gacchati. Gramam is, can we say adaraha? The local adaraha means where the action happens, right? Devadattaha gramam gacchati. But the gramam is not yet reached. How can we say that a gamana kriya happens in the locus grama? It cannot take the adaratvam, right? Yes. Similarly, Devadatta enters the house. The praveshana kriya is he enters into the house, not that praveshana kriya happens in the house.
It cannot be Adhara. So because it is not Adhara, therefore we cannot bring the word karma as anuvritti from those sutras. I mean that sutra, Adishingstasam karma. Therefore, and also in this example, also Odanam Pachati, Saktun Pachati, in this example it's very clear, Odana cannot be the Adhara of the Pachana Kriya. Adhara is where the Odana is kept. That could be Adhara Stali. But Odanam is what is cooked. Object of cooking is Odanam. Therefore, these do not enjoy the status of Adhara. Therefore, Karma Sanya na bhavati. Karma Sanya na bhavati. Understand? But Odanam is Karma Ditya Sanya. Vibhakti, no? Ditya Vibhakti. That is why by the sutra only. If this karma is not there, then what will happen? Odana becomes the Adhara. That is meaningless. That is why karma is then the sutra. That is what he says. Odanam Pachati. Therefore, it is karma. Therefore, only Odanam. To give the Otherwise, karma sanya, so the karma word is added in this couple. yes, that is why. If karma, the word is not there, if you bring that karma, the word as anuvritti from the other sutra, then karma, then Adhara also will come. Then that is meaningless. Because Odana doesn't enjoy the status of Adhara. Then how can you say that Adharaha karma iti? No. Therefore, only karma, the word is added in this sutra. Okay, now let us read again. Vastutaha prakata sutre adishing tasam karma iti asma sutrat karma iti padasya anuvritti avashyam sambhavati. Okay, avashyam. Etadrisham anuvrittim tyaktva. We can bring the word karma as anuvritti from the sutra, right? But what Pani Maharshi had done is etadrisham anuvrittim tyaktva Pani Maharshina Prakrita Sutre Punaha again karma iti padasya nirdesha kritaha. He has mentioned karma, the padam again in the sutra. Why? You can save these two words, two letters. You can save this one word. Ayam nirdeshaha adhara iti padasya nivaranartham asti. The karma is mentioned in the sutra for the sake of negating the adhara. Adharatvam to the chittama kriyaya yat aptum praptum ishtatamam. That cannot be adhara. It doesn't want to give adhara sanya to the adharatam to it. That is why karma, the word is brought. I mean, it is mentioned in the sutra. What does it mean? Ityukte purveshu sutreshu yatra yatra karma iti padam anuvartate. Wherever the karma, the word is anuvritti, tatra adhara shabdasya api anuvritti bhavati. The next sutra, two sutras, the karma coming as anuvritti, there where adhara is understood. Adharasya karma sanya bhavati, nato adhikarana sanya. Tatrapi karma iti anuvritya graganam kriyate chet. Now, it's the same way, here also if you bring that karma, the word as anuvritti, then what will happen? Adhara also will come along with karma. Then what will happen? Parantu etadrishim anuvrittim svikarmaha chet. If you bring karma as anuvritti and therefore adhara also along with that, then what will happen? Kevalam gramam gacchati, gegam pravishyati. In this alone, in this, these two actions are no, their movement is involved. In this alone, ityadeshu udarneshu karma sanya bhavati. Here, gamana kriya and praveshana kriya. So, gramam pravishati. Gramam gacchati, gramam pravishyati. In this example alone, grama padarthasya, gega padarthasya, adharatvam asti. But what about house? Griham. Griham. Yes. Griham all same only. So, gramam gacchati. So, gramam gacchati, griham praveshati, ityadeshu udaharneshu. So, karma sanya bhavati. See, the gamana kriya is something very, I mean, the gatyartaka dhatus are something very special in the sense, the place of reach, that's what we say, destination.
will take what sanya? Karma sanya. Gamana kriya mean movement. So praveshana kriya also movement. The place where that is the destination, that will take karma sanya. Gramam gacchati geham pravishati. By what sutra? Kartu Ripsitamam. By this same sutra only. Even if this sutra is, even if karma is not there, this will not get affected, he says. Even if karma is not there in this sutra, for Gamana Kriya and Praveshana Kriya, that is the dhatus having the sense of movement, where the Grama and Geha here, that will be the Adara for the karma. Karma is this Gamana Kriyayaha Adaraha Yaha Gamana Kriyayaha Yaha Adaraha Tasya Karma Sanya, by bringing karma as anuvritti from the other sutra, and along with that Adara, the Grama and Geha, that will take karma sanya by that sutra. But anyway, that meaning we don't give, is possible. But Odanam Pachati Saptan Vibhati, in this example, Pachana Kriyayaha Adaraha, Odana cannot be. Vibhati, that cannot be the, Sattu cannot be the Adara for that. In the case of Gramam Gachati, Geham Praveshati, it happens, Grama happens to be the Adara for Gamana Kriya. And Geham, why we say Geham also can be Adara. Adara could be either Upashleshika, Abhivyapaka or Vaishayika. Right? Gramam Gachati, Geham Gachati. It can have Karma Sanya here. It can have Karma Sanya here, possible. It can, because Adaraha, Adaratvam Asti. Adara could be what Adara here? Grama. Upashleshika or Vaishayika or Abhivyapaka. Upashleshika. We can take Upashleshika. That is part of the Grama. Or Gramam, can be Vishaya also. Tad Uddishya Karma Karoti. So it can fall either one of the, whatever it may be. Okay. Adaraha possible. Like Vishaya Saptami, one example we gave. What is the example? Vaishayika Saptami. What is that example? Mokshe Ichchati. Mokshe Ichcha Asti. Right? So, Mokshe Ichcha Asti. Abhivyapaka could be Samipyam. Here it is. See the example. So, Vyapakam, it cannot be Vyapaka. Either it should be Upashleshika or Vaishayika. One of the Adara can be there for the Gramam Gachati, Grama and Geham Pravishati. So here Upashleshika, Samipya Adarena Praptam. So Dware Niyuktaha, Mase Diyate, Gangayam Goshaha. So Ganga Yaga Samipe. So Gramasya Samipe. That meaning is possible. Or Vaishayika if you take. Suhridi Vishwasaha, Shastra Punyam, Akashe Kaha, Manasi Sankalpaha. And okay. So you can take it as a Upashleshika. Possibility of Upashleshika is not Vishaya. Upashleshika is that Gramam could be Upashleshika, Gegam could be Upashleshika, right? Samipyam. Gragam Pravishati. So therefore here Adara is there, and therefore by if karma is, the word is not there, the Gega which is Yadara, Grama which is Yadara can take karma sanya if even if karma is, the word is not there in the sutra. But with regard to Odanam Pachati and Sattun Vibhati, Odanam doesn't enjoy any of the Adara. We cannot take Odanam to be Upashleshika or Vaishayika or Abhivyapaka. Abhivyapaka, of course, ruled out. It cannot be Vaishayika. It cannot be Upashleshika. And here at least Grama and Geha can be Upashleshika Saptami. Upashleshika Adhikarana, possible. But here it is not possible at all. Therefore, no Adaratvam Asti. Therefore,
If Adaratvam is not there, then how can you add in Karma Sanya? It is not possible. Unless you have Karma in the Sutram itself, then we will not have Karma Sanya for Odana and Saktun. And Adara is also not possible. Karma Sanya is also not possible. Right? That's why Tata Ma Bhut. Therefore, Kartuhu Ipsitamaha Nityameva, whether Adarattam is there or Adarattam is not there, Karma Sanya will be there. If it is Ipsitatama, Karma Sanya Avashyam Bhave. Iti Spashtikartum Adara Binne Stale Api. This is the example for Adara. This is the example for Adara Abhava. Adara Abhava Stale Api. Karma Sanya Vidhanartham Panini Magarshina Prakrita Sutre Karma Padasya Pratak Grahanam Kritam Asti. That is the meaning. Follow. Yes, Jay. Grama is Aupashleshika Adhikaranam. Therefore, here we don't have problem Aupashleshika. Therefore, if the karma, the word is not there in the sutra, then by bringing karma anuvritti from the previous sutra along with adara, therefore adara becomes karma, karma sanya katvat, karma sanya vidya vibhakti. There is no problem. What about here? Here it is not possible. Therefore, only it says whether adaratvam astiva nastiva, adaratva abhave or abhave. If it is kartava ipsitavam, that will take karma sanya only. That is why karma, the word is required in the sutra. Okay. But therefore we say Gramam Gachati, therefore only we explain that. That is Gamana Kriyayaha Palam Devadattaha Kutra Drishyati Grama Sanyoga Vyapara Anukula Rupena, Grama Sanyoga Rupena, right? That is why it takes Grama is Karma. That is why Karma Sanya. We don't take Grama as Adhikaranam. Because here Karma, the word is there in the Sutra. If Karma is not there in the Sutra, then Grama can be taken, we can take it as Aupashleshika Adhikaranam. Therefore, it can take Karma Sanya, Karma Adaraha Karma iti. Because the word Karma is there, so now that problem is solved. We have a common thing for whether Gramam Gachati or Geham Pravishati, Odanam Pachati or Saktun Pipati, all the four we can explain. Devadatta's he sees a palam of the Gamanakriya in Grama, therefore Grama is Karma Sanya, Kartu Isitamam, therefore Vidya. Similarly, Gegam also. Praveshana Kriyayaha palam, Karta, that is Devadattaha Kutra Pashyati, Gehe Pashyati, therefore Karma Sanya. Similarly, here Pachana Kriyayaha palam, Kutra Pashyati, Devadattaha Odane, therefore Odanam Karma Sanya. Similarly, Vibhati. Pana Kriyayaha Palam Kutra Pashyati Saktum. Therefore, Karma Sanya. Therefore, by having karma, we can explain everything as karma. In these two cases, Grama and Gegha happens to be Adara. In these cases, two cases, Odana and Saktu is not the Adara. It is Anadara. Adaratva Abhave api tasya Karma Sanya ishyate. Therefore, he says karma in the sutra. Makes sense? Understood. Yes, Jay. Yes, that's why it is given here. Okay. So, Adara, as we saw, three types of Adara. This Gamana Kriya, Gramam Gachati is what Adara we can take. We cannot take Avivyapaka. We can take Aupashleshika, Samipyam, Pashleshikam. Aupashleshikam, Gega. Even though it is Adara, but by the Sutra it takes not Adaratvena Karma Sanya, by the Sutra itself Karma Sanya. Yeah, Tatu Ipsitamam Karma. That is how we have to take it. That's what we explain also. Gamana Kriyayaha Palam Kutra Pashyati. What is the Palam? Sanyoga Rupa Palam. Right? Grama Sanyoga Rupa Palam Karta. The Sanyoga Rupa Palam Grame Pashyati. Therefore, Karma Sanya. Similarly, Pachana Kriyayaha Palam. The Dikliti Rupa
phalam odane pashyati devadattaha. Therefore, odana is karma. Okay. कर्मकारकस्य त्रयः भेदः कर्तुः ईचिततमं कर्म इति सूत्रेण विहितायाः कर्मसंज्ञायाः अग्रे त्रयः भेदः भर्तृहरिणा वाक्यपदीये निर्दिष्टाः सन्ति तत्र विद्यमाना कारिका इयम्. So three types of karma संज्ञायाः three vedas, three differences are there. निर्वर्त्यं च विकार्यं च प्राप्य च इति त्रिधा matam. This is about karma, but Mundaka Upanishad we saw the action required for four things: samskarya, vikarya, utpadya, apya. Remember, Shankaracharya mentions these four. Anyway, but here karma is talking about tatra echittamam karma chaturthanyattu kalpitam. The Vakyapadiya Vartarya, he says karma sanyayaha asyaha karikayaha pratamayam pankto vartarihi ipsitam karmanaha. Nirvartya means accomplishing, vikaryam changing, modification, prapyam is gaining, utpadyam is not there. Okay. By karma, what you can accomplish is four things. That is said in the Upanishad. I mean, in the commentary to Mundaka Upanishad by Shankaracharya. But here we are talking about karma sanyayaha vedaha. The three types of the nirvartyam, vikaryam, prapyam. Three types of karma. Karma here referring to the object. Nirvartyam karma, nirvartyam is that is producing, utpadyam only. Ityukte tat karma yat kriyayaha vyapara purvam naiva asit apitu kriyayaha vyaparena asi nirmanam bhavati. That's why it's utpadyam, something which is produced. Okay, nirvartyam. Samskaryam is not there. Okay, samskaryam also comes, I think it is included in the vikarya. Samskarya means purification. Okay, anyway. So now the three types of karma is possible. One is that which is produced. Yata devadattaha kumbham karoti. Devadattaha kumbham karoti. Kumbha was not there before. Devadatta produces that. Therefore, nirvartyam, that is utpadyam. Kumbha padarthasya nirmanam asyaha kriyayaha vyaparena eva abhavat. Therefore, kumbha padarthasya nirvartyam karma iti asti. Similarly, vakyam madati, katham likati, all this chitram chitrayati. Ityadishu udaharaneshu vidyamanam karma nirvartyam karma. Vikaryam is that which is modified. Ityukte yate kriyayaha vyaparat avasyam asit parantu yasya swarupe kriyayaha kinchit parivartanam. That's a vikara. Kriyayaha prarambhat purvam idam karma भिन्न स्वरूपे आसीत् परंतु क्रियायाः अस्मिन् कर्मणि परिवर्तनं जातम्. यथा देवदत्तः ओदनं भजति वचनक्रियायाः पूर्वम् ओदनस्य स्वरूपं तण्डुलात्मकं भवति, कठिनं भवति, शुष्कम् आसीत्. परन्तु पचनक्रियायाः तस्मिन् रूपे परिवर्तनं भवति. तथा च पचनक्रियायाः अन्ते ओदनाः विक्लिन्नाः आर्द्राः भवन्ति, becomes soft and wet. Therefore that is vikarya karma. अनेन प्रकारेण अत्र कर्मसंज्ञ पदार्थस्य स्वरूपे by action परिवर्तनं भवति. Therefore vikarya कर्मणः उदाहरणम्. एवमेव शत्रुन् हन्ति. Shatru was alive, now he is killed. वृक्षं चिनत्ति. All these are examples for vikaryam. Apupan kadati. Apupan kadati, not it produces. Apupan kadati means apupa, the heat in apupa undergoes modification, digested. So, vidyamanam karma, all these are vikaryam karma, it is vikriyate. So, prakriti vikati bhavasya, that also comes under this. That swarnam kundalam karoti, mukam vachalam, this is a good example. Mukam karoti vachalam, pangum langayate. There, both are karma. Mukam vachalam karoti. Yaha, kaha, Ishvaraha. Ishvaraha karoti. Kim karoti? Mukam vachalam karoti. Mukam is Dumb person. Dvitiya Vibhakti. Yeah, Dvitiya Vibhakti, yes. Deaf. Mukam vachalam. Not deaf. Mukam vachalam is dumb. Huh?
Then vachalam karoti makes a eloquent speaker. So mukam vachalam karoti. So prakriti vikati bhavasya udaharanapi karma pada vishe padasya vishe bhavanti. Swarnam kundalam karoti means what? He converts swarna into a kundala. Similarly, he converts a muka into a vachala. Both are karma. Both are karma only. Mukam vachalam karoti is a good example. Prapyam karma iti yukte tatra स्वरूपे यस्य स्वरूपे क्रियाया किंचित परिवर्तनं जातं नैव दृश्यते. Like क्रियायाः पूर्वम् इदं कर्म यस्मिन् स्वरूपे आसीत् तस्मिन् स्वरूपे एव क्रियायाः पश्चादपि अन्ते अपि भवति. Like देवदत्तः चित्रं पश्यति. दर्शनक्रियया क्रियया चित्रस्य स्वरूपे किं परिवर्तनं भवति? किमपि न भवति. Therefore प्राप्यं कर्म. ग्रन्थं पठति. What happened to ग्रन्थ? ग्रन्थ remains as it is. ग्रामं गच्छति. धनं ददाति. शिवं वन्दते. इत्यादिषु उदाहरणेषु अपि कर्म एव गृह्यते. प्राप्य कर्म एव गृह्यते. So there are example for 3 types of karma. Therefore here this is example for vikarya karma. That's a good example. Mukam karoti. So prapya karma, vikarya karma, and nirvarti karma. Nirvarti means something which is produced. Utpadya karma. Okay. So kra dhatu is not vikarmaka dhatu, but here we have 2 karma. Here 2 karma. This is not kra is the vikarmaka dhatu. It is not in the list, I think. It is not in the list. Is it there in the list among the ni, hri, kri? No, krish alone is there. Kri is not there. Let me check, confirm it again. The vikarmaka dhatu, whether it is there or not. Kri dhatu. Ni, hri, krish, vaham. Kri dhatu not there. It's it is kri dhatu is. Sakarmaka it has given in It is website. sakarmaka dhatu only, not vikarmaka dhatu. But the example mukam karoti vachalam, a good example for this. Good example for kartu hijitam karma, where the karma is these 2 types, vikaryamana karma. So prakriti also will be in karma, and vikriti also will be enjoy karma sanya. So that's what he says. Prakriti vikriti bhava rupasya udaharanam. So prakriti also will be. Prakriti means which is the karanam. Vikriti is a karya. So karanam also will be karma. Vikriti also will be karma. So Swarnam is Karanam, Kundala is Karya. Mukam is because Vachala is the effect. So Mukam Vachalam Karoti. Can you say this Swarnam Kundalam Karoti? That is an example for Prapyam Karmam also. Because Kriya Parivartanam. Kriya Parivartanam is Vikaryam, no? Prapyam karma is no change happens. Parivartanam neva jayate. Parivartanam. Yasya swarupe kinchit parivartanam jatam neva drishyate. Devadatta chitram pashyati. What happened to Chitra because Devadatta sees? Okay, Ji. I didn't see that neither. So nirvartyam is something which is accomplished, something which is produced. Devadattaha kumbham karoti. Devadattaha kumbham karoti. Kriyayaha vyaparat purvam naiva asit. Apitu kriyaya vyaparena asya nirmanam bhavati. So this you can ask this question is valid. Then mukam karoti vachalam. Can it be nirvartyam karma? No, no. Possible. Yeah. No. Why it is not? Okay. That confusion can come. Prapya karma is not possible because prapya karma there is no parivartanam in the karma. Right? That is what Swarupe Parivartanam nasti. parivartana. But here, Vikaryam or Nirvartya, between these 2 confusion can be possible. Nirvartyam is before Vyapara it was not there.
After Vyapara, it comes to existence. So Devadattaha Kumbham Karoti is Kumbha not there, Kumbham is produced. Comes after the Vyapara. And similarly here, Devadattaha Odanam Pachati. Odanam was there in the form of Tandula. In the form of Tandula, then it undergoes changes, therefore becomes Odanam. So Vyaparat, Kriyayaha Vyaparat, कर्म क्रियायाः व्यापारात् अवश्यमासीत् परन्तु यस्य स्वरूपे किञ्चित् परिवर्तनं भवति क्रियायाः प्रारम्भात् पूर्वम् इदं कर्म भिन्नरूपे स्वरूपे आसीत् क्रियायाः अस्मिन् कर्मणि परिवर्तनं जातम् a change is brought in the karma in the object by action, but here it is nirvartya means something which is produced. Vakyam vadati, there is no conversion of something into something. Katham likati, chitram chitrayati. Kumbham karoti, you may say, it was clay before, it is converted into kumbha. Then you can say, Devadattaha mrit kumbham karoti, you can say. But mrit is not there, right? So kumbha is something which is nirvartya produced. That is vivaksha. Therefore, nirvartyam karma. Here, the mrit is not given. If mrit is given, then you can say vikaryam karma. Mrit is swarnam is converted into kundala. Similarly, mrit is converted into gata, possible. Mrit is not mentioned. Okay, don't take that mrit example. That is, instead you can take this example. Katham likati, chitram chitrayati, all these are good examples. Something is utpadyam produced. Vikaryam karma is something undergoes changes. So there would be prakriti vikriti bhava. Something is converted into something. So therefore, here, this example, that karma, what was there before, prakriti rupena, and that karma which is there after vikriti, both are karma. Therefore, both will take karma sanya. That is what the Vardhari in the Vakya Padiyam says. 3 types of karma is there. Tatra ipsitam karma. All these are ipsitam karma only. Nirvartyam, vikaryam, prapyati, tridhamatam. So all the 3 should be taken as karma only. Karma can be in this form. So if you take kundalam, suppose it's not there. Devadattaha swarnam karoti means he produces swarna. No, he does some action in swarna to make it into kundala. What karaka you will assign to kundala and swarna? Swarnam is converted into kundalam. You cannot assign any other karaka. So kartuha ipsitam karma is on these 2 things, 2 padartha. Therefore, both will take karma sanya only. What type of karma, if you ask, among these 3, which one will take? Vikaryam. Therefore, vikaryam karma. Vikaryatvat, both are karma. That is the answer. Vikaryatvat, both are karma. Because karma can be either of these 3, and this is not a vikarmaka dhatu. Vikarya karmakatvat, prakritehe api karma sanya, vikritehe api karma sanya. You can note this. It's a good example. Mukam karoti vachana. Similarly, pangam langayate girim. Pangam girim langayate. Langayate is, in fact, it is nijanta dhatu. That we don't have problem. Because causative. Nijanta dhatu. Right? Yes. It is nijanta dhatu. Nijanta dhatu can take to karma. Right? Like patayati. Chatram, pustakam patayati. Possible. Right? All this. Vikarmaka dhatu. Karma can take. So, pangam langayate, that is, we don't have a problem. That is vikarmaka. But here it is vikarya karmakatvat. Therefore, both will be karma sanya. Okay. We'll stop here. Yes. Yes. Okay. I won't be able to post this video in our channel now. Let us see what happens after some time. Please. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate
Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyavadaha. ಧನ್ಯವಾದ ಜಿ. You could find Dhanyavad. anyone who can Help you with, Jay? Who can help you? Did you get the Google support? overcome this problem. ரொம்ப it's very difficult கஷ்டம் பட் let us see what happens. One of the students உங்க மாதிரி தான் ஒரு ஸ்டூடெண்டோட சன் வந்து இஸ் ஒர்க்கிங் இன் கூகுள். ஒரு ஹோப் அதுல ஒரு ஹோப் இருக்கு. he said he will talk to his team and do something. And the hacker has put 3 videos and 3 videos are crossed. I mean, so many views are there more than our channel, our video views. Somebody has viewed more than நம்ம சேனல் எவன் பார்க்க போறான் அது தெரியும். பட் அவங்க அந்த வீடியோ வந்து நிறைய பேர் பார்த்துருக்கான். ஒன் டேல வந்து 2.4K views, 2,400 people. But the Our Google people only subscription. can help you. அதுக்கு என்ன ஃபர்ஸ்ட் யூடியூப்ல கம்ப்ளைண்ட் ரெஜிஸ்டர் பண்ணோம். அதுக்கு ட்விட்டர்ல அக்கௌண்ட் இருக்கும். நேற்று தான் ஒரு எனக்கு ட்விட்டர்ல அக்கௌண்ட்லாம் கிடையாது. ஃபர்ஸ்ட் டைம் கிரியேட் பண்ணி ஐ லாஜ் கம்ப்ளைண்ட் த்ரூ ட்விட்டர் எக்ஸ் இருக்கு இல்லையா, அதுல பண்ணிருக்கேன். அண்ட் மை ஸ்டூடெண்ட் ஆல்சோ இன்னொரு ஸ்டூடெண்ட் இருக்காரு. அவங்களும் வந்து இது மாதிரி என் பேர் சொல்லி ஆல்சோ ஹேஸ் ரெஜிஸ்டர்ட் கம்ப்ளைண்ட். அண்ட் நவ் ஜஸ்ட் நவ் ஐ காட் அ மெசேஜ், ஒரு thank you for your video report on August 3. We will take a careful look at the content. சொல்லிட்டு கூகுள்ல ஐ மீன் யூடியூப்ல இருந்து ஒரு மெசேஜ் வந்திருக்கு. நான் ஃபார்வர்ட் பண்ணிருக்கேன் நம்ம குரூப்ல. ஜஸ்ட் நான் பாருங்க. அண்ட் ஒன் ஆஃப் அவர் ஸ்டூடெண்ட் வேற சன்ஸ்கிரிட் குரூப்ல இருக்காங்க. ஐ திங்க் சுஷீலாஜிக்கு தெரியும். அப்படின்னா ரமாஜி உங்களுக்கு தெரிஞ்சிருக்கும்னு நினைக்கிறேன். கீதா காமாட்சி. Geeta. Yeah, Sushila's friend. அதான் அவங்களுடைய ஹஸ்பண்ட் கூட ரீசெண்டா ஐ திங்க் சம்திங் ஆச்சு இல்லையா அவங்க. ஸோ அவங்களுடைய சன் வந்து யூஎஸ்ல இருக்காங்க. ஷீ சென்ட் அ மெசேஜ் எஸ்டர்டே. ஸோ என்ன சொல்லுங்க ஜி, எனக்கு சொல்லுங்க பையன்கிட்ட சொல்றேன். நாங்கள் நம்ம டீட்டெயில்ஸ் அனுப்பிச்சிருக்கோம் அவங்களுக்கு. Okay. யூஎஸ்ல கூகுளில் ஒர்க் பண்றாரு போல இருக்கு. ஸோ அந்த சேனல்ல ரெக்கவர் பண்ணி அவர் கொடுத்தா ரொம்ப நல்லது. அதுக்கப்புறம் ஐ ஹவ் டு ப்ரொடெக்ட் வித் பாஸ்வேர்ட், ஸ்ட்ராங் பாஸ்வேர்ட் அண்ட் 2-step வெரிஃபிகேஷன். அதெல்லாம் இப்போ மற்றதில் பண்ணியிருக்கேன். டைமிங் வேற ஒரு சேனல் சும்மா ஒன்று கிரியேட் பண்ணி. ஆனால் எவ்வளோ ஒரு நாளைக்கு இந்த சேனல்ல இருக்கிற எல்லா வீடியோவும் சேஃப் கார்ட் பண்றதுக்கு ஆல்ரெடி சில ஸ்டூடெண்ட்ஸ் வந்து எல்லாத்தையும் டவுன்லோட் பண்ணிட்டாங்க. நம்ம கிளாஸஸ் எல்லாமே டவுன்லோட் பண்ணிட்டாங்க. நம்ம கிளாஸ் நிறைய இருக்கு. எப்படியும் ஒரு 800 கிளாஸஸ் இருக்கும் சான்ஸ்கிரிட் மட்டும். ஐ மீன் வாட் எவர் வி ஹவ் பீன் லேர்னிங் ஃப்ரம் சின்ஸ் 2015 hours and 2016. Now we cannot unsubscribe, no, Sharanji, that channel. If we unsubscribe, then we will lose all the. unsubscribe பண்ணா உங்களுக்கு சேனல் இருக்கும். சேனல்ல ஒன்றும் கண்டென்ட் அது doesn't make any difference. unsubscribe பண்றதுனால வந்து not that you won't be able to see, you can of course you can view. unsubscribe பண்ணனால அவனுக்கு ஒன்றும் பெரிய லாபமும் கிடையாது, நஷ்டமும் கிடையாது. ஓகே, there's no point அதுல. அதான் சேனல்ல இப்போ வந்து அவன் வீடியோ ஏதாவது அப்லோட் பண்ணலாம். அப்லோட் பண்ணிட்டு அதுல ஏதாவது சீனு ஏதாவது வைலண்ட் கண்டென்ட் அது மாதிரி எல்லாம் இந்த டெரரிஸ்ட் செக்ஷுவல் கண்டென்ட் அது மாதிரிலாம் போட்டா நம்ம பாக்குறவங்க நினைப்பாங்க, ஓ இந்த நான் தான் பண்ண நினைப்பாங்க. அது மாதிரி ஒரு அதுக்கு ஐ மீன் வயலேட்டிங் தி கவர்மெண்ட் ரெகுலேஷன்ஸ் ஆல்சோ சம் பாசிபிள். அதனால தான் வந்து யூடியூப்ல முதல்ல ட்விட்டர்ல முதல்ல கம்ப்ளைண்ட் பண்ணோம். ஃபர்ஸ்ட் ஆக்ஷன் அதான். இது இன்னொரு ஸ்டூடெண்ட் மூலமா தான் ஒரு போலீஸ்க்கு கேட்டாரு. அவர் சொன்னா அவர் நீங்க சென்னை போலீஸ்ல கம்ப்ளைண்ட் பண்ண. பட் இதெல்லாம் வந்து அவ்வளவு சீரியஸா கம்ப்ளைண்ட் பண்ற விஷயமா இல்லை. எவனும் எடுத்துக்க மாட்டான். முதல்ல சைபர் கிரைம் போனீங்கன்னா they will not take it so seriously அவர் கம்ப்ளைண்ட் ஆல்சோ. இதெல்லாம் பெரிய விஷயமா விட்டுருவாங்க. ஏன்னா அவங்க பெரிய பெரிய அக்கௌண்ட்லாம் வந்து ஆக்ட் பண்றவங்க நம்மளுக்கு ஒண்ணுமே கிடையாது. ஆக்சுவலி முதல்ல சப்ஸ்கிரைபர்ஸ் பெருசா கிடையாது. அண்ட் இதனால வந்து இட்ஸ் நாட் அ வெரி ஃபேமஸ் சேனல் ஆல்சோ டு ஹேக் இட். ஏதோ கத்துக்குட்டி ஏதோ நான் பண்ணிருக்கு இது மாதிரி. பட் திங் இஸ் லாட் ஆஃப் வீடியோஸ் இருக்கு. அந்த வீடியோஸ் எல்லாம் போயிடும். அதாவது சேஃப் கார்ட் பண்றதுக்கு எல்லா வீடியோஸையும் டவுன்லோட் பண்ணிருக்கு. ஆல்மோஸ்ட் ஆல் த வீடியோஸ் சேஃப் கார்ட் பண்றது. பட் இந்த பிளேலிஸ்ட்ல நாங்க போய் பார்த்தா சேம் இதுதான் இருக்கு. பிளேலிஸ்ட்ல நீங்க வீடியோல போய் பாருங்க, காட்டம் பாருங்க. இப்ப வீடியோல நேற்று 3 வீடியோ போட்டிருந்தோம். அதுல இப்போ 2 வீடியோ மட்டும்தான் இருக்கு. இன்னொரு வீடியோ காணும்.
ஆமா ஆ. ரெண்டு ரெண்டு தான் பார்த்தேன் ஜி, ரெண்டு yesterday பார்த்தேன் நானு. இல்ல yeah மூ- மூணு yesterday இருக்குது. there were 3 videos, now Yeah, only 2 only two yeah are the yes. ஓ, yeah I You can saw see 2. பிளேலிஸ்ட்ல அதெல்லாம் ஆட் பிளேலிஸ்ட்ல கிடையாது. அது பிளேலிஸ்ட்ல ஆட் கிடையாது. ஆகல அதுதான் பிளேலிஸ்ட் எப்படி ஆட் ஆகும்? அவன் தான் பிளேலிஸ்ட் இல்ல, கிரியேட் பண்ணி தானே அதுல ஆகும். யூடியூப் சேனல்லே தான், நம்ம சேனல்லே தான் போய் பார்க்கணும். பிளேலிஸ்ட்ல yeah நம்ம பாத்தீங்கன்னா உங்களுக்கு தெரியாது. பிளேலிஸ்ட் நான் கிரியேட் பண்றது. ஒரு ஒரு அந்த சீரீஸ் ஆஃப் வீடியோஸ் போட்டு அந்த அது வந்து ஒரு பிளேலிஸ்ட்ல ஸ்டோர் பண்றது. பிளேலிஸ்ட்ல பார்த்தா ஒன்றும் இருக்காது. வீடியோல போய் பார்க்கணும். சேனல் என்னென்ன வீடியோ இருக்கு, கண்டென்ட் இருக்குன்னா அது வீடியோல போய் பார்க்கணும். நாட் இந்த பிளேலிஸ்ட். பிளேலிஸ்ட்ல வந்து என்னுடைய வீடியோஸ்லாம் ஒரு கேட்டகரைஸ் பண்ணி போடுறது தான் பிளேலிஸ்ட். இவன் இதுக்கு அது மாதிரி போடணும். இது வந்து இந்த வீடியோ ஆச்சு. ஸோ இந்த ரெண்டு வீடியோ மட்டும் தான் நோ யூ கேன் see. நேத்திக்கு நைட் 3 இருந்தது. யா இப்ப 2 தான் இருக்கு. அது ஒரு நாள்லயே அது வந்து 2400 பேர் பார்த்திருக்காங்க. பரவாயில்லையே, நாள் தேங்க்ஸ் டு ஹிம். நிறைய பேர் பார்த்திருக்காங்க. ஓகே. இல்ல இப்ப எங்களோட சப்ஸ்கிரிப்ஷன்ஸும் அவனுக்கு கிடைக்கும் அப்ப இல்லையா what shall we do? பண்ணாத அது என்ன பண்ணணும் ஜி? அதான் அப்ப can we safeguard this or எப்படி பண்ணணும் அதான் கேட்டேன். உங்களுடைய சப்ஸ்கிரிப்ஷன் வச்சு ஒன்றும் பண்ண முடியாது. என்ன பண்ணுவோம்? இல்ல ஒண்ணும் பண்ண முடியாது. அவனுக்கு கூட கிடைக்கும் இல்லையா? இப்ப நாங்க unsubscribe பண்ணாக்கதான் குறையும் அவனுக்கு. பட் நாங்க அதை நீங்க unsubscribe 10 பேர் பண்ணிட்டோம்னா பண்றது எங்களுக்கு 10 பேர் பண்றதுனால அவனுக்கு என்ன ஆமா, லாபம்? it's adding a drop to the அது ocean கடல்ல மாதிரி. போட்ட பெருங்காயம் மாதிரி ஒண்ணுமே கிடையாது அவனுக்கு. It doesn't matter at all whether you subscribe it or unsubscribe it. Doesn't matter at இது all. ஆக்சுவலா நீங்க பிரைவேட்டா தானே பண்ணியிருந்தேன் ஷரண்ஜி. அது எப்படி அது அவன் எல்லாம் பார்த்தான்? only your students can see that இல்லையா? அது அப்படியா? சேனல் இஸ் பப்ளிக் இல்லையா? ஓ சேனல் okay. பப்ளிக் தானே. அது பிரைவேட்டா பண்ண முடியாதா? அது நம்மளுடைய private. பேங்க் அக்கௌண்ட்டே ஹேக் பண்றாங்க. இது என்ன பெரிய விஷயம்? உங்களுடைய பேங்க்ல உங்களுக்கு தெரியாம உங்க கார்டை யூஸ் Yeah, பண்ணாமே bank account. ஏடிஎம்ல இருந்து பைசா எடுக்கிறான். ஆமா, What ஆமா. about But this உங்க big thing? account has been hacked இல்ல ஜி? உங்க account has been hacked. Yeah, அதுதான் Google account has been hacked. அதுதான் That is சொல்றேன். the That's what has happened. My Google account ம். வேற என்ன ஹேக் பண்ணான்னு வச்சுங்க. நாட் மை பேங்க் அக்கௌண்ட். ஓகே. கூகுள் தான் ஹேக் பண்ணிருக்கேன். என்னுடைய கூகுள் அக்கௌண்ட், இமெயில் அக்கௌண்ட் அண்ட் யூடியூப் கனெக்டட் டு தட் இஸ் ஹேக். அதனால தான் ஹேக் பண்ணதுனால தான் வந்து அவனுடைய வீடியோஸ் இருக்கு. அந்த ரெக்கவரி மெயிலையும் ஹேக் பண்ணியாச்சு. ரெக்கவரி மெயில வந்து அது ஹேக் பண்ணல. ரெக்கவரி மெயில வந்து சேஞ்ச் பண்ணிட்டான். நான் என்னுடைய பர்சனல் மெயில் தான் ரெக்கவரி இமெயில். அந்த ரெக்கவரி இமெயில வந்து அவன் சேஞ்ச் பண்ணிட்டான். ரெக்கவரி இமெயில் ஹேக் பண்ண முடியாது. ஏன்னா அது வந்து ஏன் பண்ணலன்னு தெரியல. அது பண்ண முடியாது, பண்ணல அவன். இப்ப நான் அது வந்து ஸ்ட்ராங் பாஸ்வேர்ட் போட்டு ப்ரொடெக்ட் பண்ணிக்கிறதுனால அது 2 ஸ்டெப் வெரிஃபிகேஷன். அதனால அவன் பண்ண முடியாது. பட் முன்னாடி ஏன் பண்ணலன்னு தெரியல. அண்ட் மொபைல் நம்பர் இந்த வெரிஃபிகேஷன் இருக்கும் இல்லையா, மொபைல் நம்பரை சேஞ்ச் பண்ணிட்டான். என் மொபைல் நம்பர் இல்லை, அது வேற ஏதோ மொபைல் நம்பர் காட்டுது. இந்த வெரிஃபிகேஷனுக்கு வந்து அவன் ஒரு கோடு வரும், கூகுள் கோடு அனுப்புவாங்க இல்லையா. அந்த மொபைல் நம்பர் வந்து என் மொபைல் இல்லை, வேற ஏதோ மொபைல். அண்ட் அதே மாதிரி ரெக்கவரி இமெயிலையும் அவன் சேஞ்ச் பண்ணியாச்சு. அது வேற ஏதோ ஒரு இமெயில் காட்டுது. இமெயில்லாம் ஃபுல்லா காட்டுது. அது ab.gmail.com சம்திங் லைக் தட். ஏதோ இட் ஷோஸ் நாட் கம்ப்ளீட்லி. ஸோ அதனால நான் என்னுடைய இமெயில் கூகுள் அக்கௌண்ட் ஆக்சஸ் பண்றதுக்கு எல்லாருடைய இதையும் க்ளோஸ் பண்ணிட்டான். ஸோ அதர் தன் யூடியூப் நவ் நோபடி கேன் ஹெல்ப். ஸோ யூடியூப் தான் வந்து இதுக்கு ஆக்ஷன் எடுத்து ரெக்கவர் பண்ணி கொடுக்கணும். ஸோ அதனால let's see what happens. Maybe it can come or it may go. We don't know. Sarla, wait and watch. அவன் ஆட் பண்ணி வீடியோ எல்லாம் delete பண்ணிட்டா you will not be able to see our classes at all. Past videos எல்லாம் gone. அதுக்கு தான் வந்து எல்லா வீடியோஸையும் டவுன்லோட் பண்ணி வச்சிருக்கு. இன் கேஸ் தேவைப்பட்டால் வேற சேனல் கிரியேட் பண்ணி அதுல வீடியோஸ் அப்லோட் பண்ணலாம். Just for the sake of our purpose, study purpose. Yes, Ji. That's not an easy job. Athana video download பண்றது. Yeah, the download பண்றது challenge. But some students have done. பண்ணிட்டாங்க. They have done most of the videos they have done. இப்போ uploading into a new video channel அது ப்ராப்ளம். ஏன்னா ஒரு நாளைக்கு 5 வீடியோ மேல பண்ண முடியாது. There's some restriction. ஸோ அதனால அப்படி பண்ணா அது டேக்ஸ் டைம். ஒரு நாளைக்கு 5 வீடியோன்னா அப்போ இட் கோஸ் ஃபார் மந்த்ஸ் ஸ்லோவா பண்றது. பட் எனிவே த வீடியோஸ் ஆர்
safeguarded, preserved, downloaded. Yes, not deleted or not made the channel inaccessible. So not a problem as of now. Let us see. Okay. Right. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಅಜ್ಜಿ. ಧನ್ಯವಾದ.